श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। माता पिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य नः कुलपतेर्वकुलाभिरामं श्रीमत्तदङ्घ्रिगलं प्रणमामि मूर्ध्ना। भूतं सरश्च महदाह्वय भट्टनाथ श्रीभक्तिसारकुलशेखर योगिवाहान् भक्ताङ्घ्रिरेण परकालगतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम्। पितामहस्यापि पितामहाया प्राचेतसा देशफलप्रदाया श्रीभाष्यकारोत्तमदेशिकाग्र्या श्रीशैलपूर्णाय नमो नमस्तात्। शुक्लाम्बरधरं विष्णुं चतुर्वर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्रुतवक्त्राद्याः पारिषद्याः परश्शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। अभङ्गुरकलादानस्थूललक्ष्यत्वमीयुषे तुङ्गाय महसे तस्मै तुरङ्गाय मुखे नमः। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति पराङ्गतिं। यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तमुनिं वन्दे प्राचेतसमकल्मषम्। गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायण महामाला रत्नं वन्दे नीलात्मजम्। मनोजवं आमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहं। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापात्रं शृण्वन् रामायणं भक्तिभूनं पुण्या रामायण महानदी। श्लोकसारसमाकीर्णं सर्गकल्लोलसङ्कुलं काण्डग्राहमहामीनं वन्दे रामायणार्णवं। यः कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादराक् वाल्मीकेर्वदनारविन्दगलितं रामायणाख्यं मधु। जन्मव्याधिजराविपत्तिमरणैरत्यन्तसोपद्रवं संसारं सविहाय गच्छति पुमान् विष्णोः पदं शाश्वतं। तदुपगतसमाससन्धियोगं सममधुरोपणतार्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशीर्षश्च वधं निशामयध्वं। श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुमरविन्ददलायताक्षं रामं निशाचरविनाशकरं नमामि। वैदेही सहितं सुरद्रुमतले हैमे महामण्टपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचेति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलं। श्रीसुन्दरकाण्डकोशाय नमः। श्रीसीतारघुनन्दनपरब्रह्मणे नमः। आञ्जनेयपरब्रह्मणे नमः। एते गन्धाक्षतपुष्पधूपदीपोत्तरयाभरणाद्यलङ्काराः सर्वोपचाराः श्रीरघुनन्दनपरब्रह्मणे नमः। धर्मात्मा सत्यसन्धश्च रामो दाशरथिर्यदि पौरुषे च प्रतिद्वन्द्वशरैनं जहि रावणिम्। आपदामुपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। तपस्वा नागपाशविमोचनः सर्गः आपदामुपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। अथोवाच महातेजा हरिराजो महाबलः किमियं यथिता सेना मूढवा तेन न ऊर्जले। अथोवाच महातेजा हरिराजो महाबलः किमियं यथिता सेना मूढवा तेन न ऊर्जले। सुग्रीवस्य वचः श्रुत्वा वालिपुत्रोऽङ्गदो ब्रवीत् न त्वं पश्यसि रामं च लक्ष्मणं च महाबलं
शरजालाचितौ वीर उभौ दशरथात्मजौ शरतल्पे महात्मानौ शयानौ रुधिरोक्षितौ अथाब्रवीद्वानरेन्द्रः सुग्रीवः पुत्रमङ्गदम् नानिमित्तमिदं मन्ये भवितव्यं भयेन तु विषण्णवदनाह्येते त्यक्तप्रहरणादिशः प्रपाला प्रपलायन्ति हरयः त्रासादुत्फुल्ललोचनाः अन्योन्यस्य न लज्जन्ते न निरीक्षन्ति पृष्ठतः विप्रकर्षन्ति चान्योन्यं पतितं लङ्घयन्ति हि एतस्मिन्नन्तरे वीरो गदापानिर्विभीषणः सुग्रीवं वर्धयामास राघवं च निरैक्षत विभीषणं तं सुग्रीवो दृष्ट्वा वानरभीषणं रुक्षराजं समीपस्थं जाम्बवन्तमुवाचः विभीषणोऽयं सम्प्राप्तोऽयं दृष्ट्वा वानरर्षभाः विद्रवन्ति परित्रस्ता रावणात्मजशङ्कया शीघ्रमेतान् सुसंत्रस्तान् बहुधा विप्रधावितान् पर्यवस्था पश्याख्याहि विभीषणमुपस्थितम् सुग्रीवेणैव मुक्तस्तो जाम्बवान् वृक्षपार्थिजः वानरान् सान्त्वयामास सन्निरुध्य प्रधावतः ते निवृत्ताः पुनः सर्वे वानरास्त्यक्तसम्भ्रमाः वृक्षराजवचः श्रुत्वा तं च दृष्ट्वा विभीषणस्तु रामस्य दृष्ट्वा गात्रं शरैश्चितं लक्ष्मणस्य च धर्मात्मा बभूव व्यथितेन्द्रियः जलक्लिन्नेन हस्तेनातयोर्नेत्रे प्रमृज्य च शोकसम्पीडितमानारुरोध विललाप च इमौ तौ सत्त्वसम्पन्नौ विक्रान्तौ प्रियसंयुगौ इमावमवस्थां गमितौ राक्षसैः कूटयोधिभिः भ्रातुः पुत्रेण मेतेन दुष्पुत्रेण दुरात्मना राक्षस्या जिह्मया बुद्ध्वा चालिता वृजविक्रमौ शरैरिमावलं विद्धौ रुद्धिरेण समुक्षितौ वसुधायामिमौ सुप्तौ दृश्येते शल्यकाविव ययोर्वीर्यमुपाश्रित्य प्रतिष्ठा काङ्क्षिता मया तावुभौ देहनाशाय प्रसुप्तौ पुरुषऋषभौ जीवन्नद्य विपन्नोऽस्मि नष्टराज्यमनोरथः प्राप्तप्रतिज्ञश्च रिपुः सकामो रावणः कृतः एवं विलपमानं तं परिष्वज्य विभीषणं सुग्रीवः सत्त्वसम्पन्नो हरिराजोऽब्रवीदिदं राज्यं प्राप्स्यति धर्मज्ञा लङ्कायां नात्र संशयः रावणः सह पुत्रेण स्वकामं हेहलप्स्यते न रुजा पीडिता वयतावुभौ राघवलक्ष्मणौ त्यक्ता मोहं वधिष्येते सगनं रावणं रणे तमेवं सान्त्वयित्वा तु समाश्वास्य च राक्षसं सुषेणं श्वशुरं पार्श्वे सुग्रीवस्तमुवाचः सह शूरैर्हरिगणैः लब्धसंज्ञावरिन्दमौ गच्छत्वं भ्रातरौ गृह्य किष्किन्धां रामलक्ष्मणौ अहं तु रावणं हत्वा सपुत्रं सह बान्धवं मैथिलीमानयिष्यामि शक्रो नष्टामि वश्रियं श्रुत्वैतद्वानरेन्द्रस्य सुषेणो वाक्यमब्रवीत् दैवासुरं महद्युद्धम् अनुभूतं सुदारुणं तदात्मा दानवा देवान् सरसंस्पर्शको विदाः निजघ्नशस्त्रविदुषश्छादयन्तो मुहुर्मुहुः तानार्तानष्टसंज्ञांश्च परासूंश्च बृहस्पतिः विद्याभिर्मन्त्रयुक्ताभिरोषधीभिश्चिकित्सति तान्यौषधान्यानयितुं क्षीरोतं यान्तु सागरं जवेन वानराः शीघ्रं सम्पाति पनसादयः हरयस्तु विजानन्ति पार्वतीस्तामहौषधीः सञ्जीवकरणीं दिव्यां विशल्यां देवनिर्मितां चन्द्रश्च नाम द्रोणश्च क्षीरोते सागरोत्तमे अमृतं यत्र मथितं तत्र ते परमौषधी ते तत्र निहिते देवैः पर्वते परमौषधी अयं वायुसुतो राजन् हनुमांस्तत्र गच्छतु एतस्मिन्नन्तरे वायुर्मेघांश्चापि सविद्युतः पर्गस्य सागरे तोयं कम्पयन्निव मेदिनीं महता पक्षवातेन सर्वद्वीपमहाद्रुमाः निपेतुर्भग्नविटपाः समूलालवनाम्भसि अभवन् पन्नगास्त्रस्ता भोगिनस्तत्र वासिनः शीघ्रं सर्वाणि यदांसि जिग्मुश्च लवणार्णवं ततो मुहूर्ताद्गरुडं वैनतेयं महाबलं वानरा ददृशुः सर्वे ज्वलन्तमिव पावकं तमागतमभिप्रेक्ष्य नागास्ते विप्रदुद्रुवुः यैस्तौ सत्पुरुषौ बद्धौ सर्वभूतैर्महाबलैः ततः सुपर्णः काकुत्स्थौ दृष्ट्वा प्रत्यभिनन्दितः विममर्श च पाणिभ्यां मुखे चन्द्रसमप्रभे वैनतेयेन संस्पृष्टास्तयोः संरुरुहुर्वर्णाः सुवर्णे च तनोस्तिघ्ने तयोराजु बभूवतुः तेजो वीर्यं बलं चौजा उत्साहश्च महागुणः प्रदर्शनं च बुद्धिश्च स्मृतिश्च द्विगुणं तयोः
तावुत्थाप्य महावीर्यौ गरुडो वासवोपमौ उभौ च सस्वजे हृष्टो रामश्चैनमुवाचः भवत्प्रसादाद्यसनं रावणिप्रभवं महत् आवामिह व्यतिक्रान्तौ पूर्ववद्बलिनौ कृतौ यथा तातं दशरथं यथाजं च पितामहं तथा भवन्तमासाद्य हृदयं मे प्रसीदति को भवान् रूपसम्पन्नो दिव्यस्रगनुलेपनः वसानो विरजे वस्त्रे दिव्याभरणभूषितः तामुवाच महातेजा वैनतेयो महाबलः पतत्रिराजः प्रीतात्मा हर्षपर्याकुलेक्षणः अहं सखा ते कास्थप्रियः प्राणो बहिश्चरः गरुत्मानिव सम्प्राप्तो युवाभ्यां साह्यकारणात् असुरा वा महावीर्या दानवा वा महाबलाः सुराश्चापि सगन्धर्वाः पुरस्कृत्य शतक्रतुं नेमं मोक्षयितुं शक्ताः शरबन्धं सुदारुणं मायाबलादिन्द्रजिता निर्मितं क्रूरकर्मणा एते नागाः काद्रवेयास्तीक्ष्णदंष्ट्राविशोल्बणाः रक्षो माया प्रभावेनाशरा भूत्वा त्वदाश्रिताः सभाग्यश्चापि धर्मज्ञा रामसत्यपराक्रमा लक्ष्मणेन सह भ्रात्रा समरे रिपुर्घातिना इमं श्रुत्वा तु वृत्तान्तं परमानोहमागतः सहसा युवयो स्नेहात् सखित्वमनुपालयन् मोक्षितौ च महाघोरादस्मात् सायकबन्धनात् अप्रमादश्च कर्तव्यो युवाभ्यां नित्यमेव हि प्रकृत्यां राक्षसाः सर्वे सङ्ग्रामे कूटयोधिनः शूराणां शुद्धभावानां भवतामार्जवन् बलं तन्न विश्वसितव्यं वो रक्षा राक्षसानां रणाजिरे एतेनैवोपमानेन नित्यं जिह्वासि राक्षसाः एवमुक्त्वा ततो रामं सुपर्णस्सु महाबलः परिष्वज्य सुहृत्सिग्धम् आप्रष्टुमुपचक्रमे सखे राघव धर्मज्ञा रिपूनामपि वत्सला अभ्यनुज्ञातुमिच्छामि गमिष्यामि यथागतं न च कौतूहलं कार्यं सखित्वं प्रति राघव कृतकर्मा रणे वीरा सखित्वमनुवेत्स्यसि बालवृद्धावशेषान् तु लङ्कां कृत्वा शरोर्मिभिः रावणं च रिपुं हत्वा सीतां समुपलप्स्यसे इत्येवमुक्ता वचनं सुपर्णः शीघ्रविक्रमः रामं च विरुजं कृत्वा मध्ये तेषां वनौकसां प्रदक्षिणं ततः कृत्वा परिष्वज्य च वीर्यवान् जगामाकाशमाविश्य सुपर्णः पवनो यथा विरुजौ राघवौ दृष्ट्वा ततो वानरयूथपाः सिंहनादंस्तदा नेदुर्लाङ्गूलान्मद्दुधूस्तदा ततो भीरिः समाजघ्नर्मृदङ्गाश्च व्यनादयन् दद्मुः शङ्खान् सम्प्रहृष्टाः क्ष्वेलन्त्यपि यथा पुरम् आस्फोट्य विक्रान्ता वानरा नगयोधिनः द्रुमानुत्पाट्य विविधांस्तस्थुष्यतसहस्रतः विसृजन्तो महानादं स्त्रासयन्तो निशाचरान् लङ्काद्वारान्युपाजग्मुः योद्धुकामाः प्लवङ्गमाः ततस्तु भीमस्तु मुलो निनादो बभूव शाखामृगयूथपानां क्षये निदाघस्य यथा घनानां नादस्सु भीतो नदतां निशीथे ततस्तु भीमस्तु मुलो निनादो बभूव शाखामृगयूथपानां क्षये निदाघस्य यथा घनानां नादस्सु भीमो नदतां निशीथे इत्यार्चे श्रीमद् रामायणे वाल्मीकिये युद्धकाण्डे नागपाशविमोचनं नाम 50 सर्गः। अथ आदित्यहृदयः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्राममगस्त्यो भगवान् ऋषिः। अगस्त्य उवाच राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरेन् वत्सा समरे विजयिष्यसि। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरेन् वत्सा समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यमक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पातिगभस्तुभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः। पितरो वसवः साध्याह्यश्विनौ मरुतो मनुः
वायुर्वह्निः प्रजा प्राणऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वसहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्पष्टामार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी रुग्यजुस्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथीप्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहतारा नामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रभोदाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेचाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवत् अथ रविरवद् निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरिपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति अथ रविरवदत् निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति इत्यार्षे श्रीमद् रामायणे वाल्मीकिये युद्धकाण्डे आदित्यहृदयं नाम सप्तोत्तरशततमः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। अथ रावणवधः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। अथ संस्मारयामास राघवं मातलिस्तदा अजानन्निव किं वीरा त्वमेव मनुवर्तसे। अथ संस्मारयामास राघवं मातिलस्तदा अजानन्निव किं वीरा त्वमेव मनुवर्तसे। पिसृजास्मै वधाय त्वम् अस्त्रं पैतामहं प्रभो विनाशकालः कथितो सुरैः सोऽद्यवर्तते। ततः संस्मारितो रामस्तेन वाक्येन मातलेः जग्राह सशरं दीप्तं निःश्वसन्तमिपोरगम्। यमस्मै प्रथमं पाप्रादादगस्त्यो भगवान् ऋषिः ब्रह्मदत्तं महाबाणमहोघं युधि वीर्यवान् ब्रह्मणा निर्मितं पूर्वमिन्द्रार्थममितौजसा दत्तं सुरपतेः पूर्वं त्रिलोकजयकाङ्क्षिणः यस्य वाजेषु पवनः फले पावकभास्करौ शरीरमाकाशमयं गौरवे मेरुमन्दरौ जाज्वल्यमानं वपुषा सुपुङ्खं हेमभूषितं तेजसा सर्वभूतानां कृतं भास्करवर्चसं सधूममिव कालाग्निं दीप्तमाशीविषं यथा परनाशगाश्ववृन्दानां भेदनं क्षिप्रकारिणं द्वाराणां परिघानां च गिरीणामपि भेदनं नानार्ध्रसिक्ताङ्गं मेदोदिग्धं सुदारुणं वज्रसारं महानादं नानासमितदारुणं सर्ववित्रासनं भीमं श्वसन्तमिव पन्नगं कङ्कगृध्रवलानां च गोमायुगनरक्षसां नित्यं भक्ष्यप्रदं युद्धे यमरूपं भयावहम्।
నందనం వానరేంద్రాణాం రక్షసామవసాదనం వాజితం వివిధైర్వాజైశ్చారుచిత్రైర్గరుత్పదః తముత్తమేషుం లోకానామిక్ష్వాకుభయనాశనం విశతాం కీర్తిహరణం ప్రకర్షకరమాత్మనః అభిమంత్రిక తతో రామస్తం మహేషుం మహాబలః వేద ప్రోక్తేన విధినా సందధే కార్ముకే బలి తస్మిన్ సంధీయమానే తు రాఘవేన శరోత్తమే సర్వభూతాని విత్రేషుశ్చచాల చ వసుంధరా స రావణాయ సంక్రుద్ధో వృషమాయమ్య కార్ముకం చిక్షేప పరమాయత్తస్తం శరం పర్మఘాతినం సవజ్రైవ దుర్ధర్షో వజ్రబాహు విసర్జితః కృతాంత ఇవ చావార్యోన్యపత్త ద్రావణోరసి సవిసృష్టో మహావేగः శరీరాంతకరశరः బిభేద హృదయం తస్య రావణస్య దురాత్మనः రుధిరాక్తः సవేగేన జీవితాంతకరశరः రావణస్య హరన్ ప్రాణాన్ వివేశ ధరణీతలం సశరో రావణం హత్వా రుధిరాధ్రీకృతచ్ఛవిః కృతకర్మా నిభృతవత్ స్వతూనీం పునరాగమత్ తస్య హస్తాద్ధతస్యాశు కార్ముకం తత్సయాయకం నిపపాత సహ ప్రాణైర్భ్రశ్యమానస్య జీవితాత్ గతాసుర్భీమవేగస్థో నైరుతేంద్రో మహాద్యుతిః పపాత స్కందనాద్ భూమౌ వృత్రో వజ్రహతో యథా తందృష్టా పతితం భూమౌ హతశేషా నిశాచరాః హతనాథా భయత్రస్తాః సర్వతః సంప్రదుద్రువుః నర్తంతశ్చాభిపేతుః స్తాన్వానరా ద్రుమయోధినః దశగ్రీవవధం దృష్టా విజయం రాఘవస్య చ అర్దితా వానరైర్హృష్టైర్లంకామభ్యపతన్ భయాత్ గతాశ్రయత్వాత్ కరుణైర్బాష్పప్రస్రవణైర్ముఖైః తతో వినేదుః సంహృష్టా వానరాజితకాశినః వదంతో రాఘవజయం రావణస్య చ తద్వధం అథాంతరిక్షే వ్యనదత్ సౌమ్యస్త్రిదశదుందుభిః దివ్యగంధవహస్తత్ర మారుతస్య సుఖో వవౌ నిపపాతాంతరిక్షాచ్చ పుష్టవృష్టిస్తదా భువి కిరంతి రాఘవరథం దురవాస్పా మనోరమా రాఘవస్తవ సంయుక్త గగనేపి చ శుశ్రువే సాధు సాధ్వితి వాగగ్ర్యా దేవతానాం మహాత్మనాం ఆవివేశ మహాహర్షో దేవానాం చారణైః సహ రావణే నిహతే రౌద్రే సర్వలోక భయంకరే తతస్య కామం సుగ్రీవమంగదం చ మహాబలం చకార రాఘవ ప్రీతో హత్వా రాక్షసపుంగవం తతః ప్రజగ్ముః ప్రశమం మరుద్గణాః దిశః ప్రసేదుర్విమలం నభోభవత్ మహీచకంపే నహి మారుతో బభూ స్థిరప్రభశ్చాప్యభవద్దివాకరः తతస్తు సుగ్రీవ విభీషణాదయः సుహృద్విశేషాः సహ లక్ష్మణాస్తదా సమేత్య హృష్టా విజయేన రాఘవం రణేభిరామం విధినాభ్యపూజయన్ సతు నిహత రిపుః స్థిరప్రతిజ్ఞः స్వజనబలాభివృతో రణేర రాజా రఘుకుల నృపనందనో మహాజాః త్రిదశగణైరభిసంవృతో యథేంద్రः సతు నిహత రిపుః స్థిరప్రతిజ్ఞः స్వజనబలాభివృతో రణేర రాజా రఘుకుల నృపనందనో మహౌజాః త్రిదశగణైరభిసంవృతో యథేంద్రः ఇత్యార్చే శ్రీమద్ రామాయణే వాల్మీకియే యుద్ధకాండే రావణవధో నామ ఏకాదశోత్తరశతతమः సర్గः ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం అథ శ్రీరామస్తుతి సర్గः ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం తతో హి దుర్మనా రామశ్రుత్వైవం వదతాంగిరః దధ్యౌ ముహూర్తం ధర్మాత్మా బాష్పా వ్యాకులలోచనః తతో హి దుర్మనా రామశ్రుత్వైవం వదతాంగిరః దధ్యౌ ముహూర్తం ధర్మాత్మా బాష్పవ్యాకులలోచనః తతో వై శ్రవణో రాజా యమశ్చామిత్రకర్షణః సహస్రాక్షో మహేంద్రశ్చ వరుణశ్చ పరంతపః షడర్ధనయనః శ్రీమాన్ మహాదేవో వృషధ్వజः కర్తా సర్వస్య లోకస్య బ్రహ్మా బ్రహ్మవిదాంబరः ఏతే సర్వే సమాగమ్య విమానైః సూర్యసన్నిభైః ఆగమ్య నగరీం లంకామభిజగ్ముశ్చ రాఘవం తతః సహస్తాభరణాన్ ప్రకృష్య విపులాన్ భుజాన్ అబ్రువం త్రిదశశ్రేష్ఠాః ప్రాంజలిం రాఘవం స్థితం కర్తా సర్వస్య లోకస్య శ్రేష్ఠో జ్ఞానవతాంబరः ఉపేక్షసే కథం సీతాం పతంతీం హవ్యవాహనే కథం దేవగణశ్రేష్ఠం ఆత్మానం నావబుధ్యసే ఋతుధామా వసుః పూర్వం వసూనాం త్వం ప్రజాపతిః
त्रयाणां त्वं हि लोकानाम् आदिकर्ता स्वयं प्रभुः रुद्राणामष्टमो रुद्रः साध्यानामसि पञ्चमः अश्विनौ चापि ते कर्णौ चन्द्रसूर्यौ च चक्षुषी अन्ते चादौ च लोकानां दृश्यसे त्वं परं तप उपेक्षसे च वैदेहीं मानुषः प्राकृतो यथा इत्युक्तो लोकपालैस्तैः स्वामी लोकस्य राघवः अब्रवीत् ऋतुश्रेष्ठान् रामो धर्मभृतां वरः आत्मानं मानुषं मन्ये रामं दशरथात्मजम् योऽहं यस्येतश्चाहं भगवांस्तद्ब्रवीतु मे इति ब्रुवन्तं काकुत्स्थं ब्रह्मा ब्रह्मविदां वरः अब्रवीत् शृणु मे रामा सत्यं सत्यपराक्रम भवान् नारायणो देवः श्रीमांश्चक्रायुधो विभुः एकशृङ्गो वराहस्त्वं भूतभव्य सपत्निजित् अक्षरं ब्रह्म सत्यं च मध्ये चान्ते च राघव लोकानां त्वं परो धर्मो विश्वक्सेनश्चतुर्भुजः शार्ङ्गधन्वा हृषीकेशः पुरुषः पुरुषोत्तमः अजितः खड्गधृद्विष्णुः कृष्णश्चैव बलद्बलः बृहद्बलः सेनानीर्ग्रामणीश्च त्वं बुद्धिः सत्त्वं क्षमादमः प्रभवश्चाप्ययश्च त्वम् उपेन्द्रो मधुसूदनः इन्द्रकर्मा महेन्द्रस्त्वं पद्मनाभोरनान्तकृते शरण्यं शरणं च त्वां माहुर्दिव्या महर्षयः सहस्रशृङ्गो वेदात्मा शतजिह्वो महर्षभः त्वं त्रयाणां हि लोकानाम् आदिकर्ता स्वयं प्रभुः सिद्धानामपि साध्यानाम् आश्रयश्चापि पूर्वजः त्वं यज्ञस्त्वं वषट्कारस्त्वम् ओङ्कारं परन्तपः प्रभवं निधनं वा ते न विदुः को भवानिति दृश्यसे सर्वभूतेषु ब्राह्मणेषु च गोषु च दिक्षु सर्वासु गगने पर्वतेषु वनेषु च सहस्रचरण श्रीमान् शतशीर्षः सहस्रदृक् त्वं धारयसि भूतानि वसुधां च सपर्वताम् अन्ते पृथिव्याः सलिले दृश्येसे त्वं महोरगः त्रीन् लोकान् धारयन् रामा देवगन्धर्वदानवान् अहं ते हृदयं रामा जिह्वा देवी सरस्वती देवागात्रेषु रोमाणि निर्मिता ब्रह्मणः प्रभो निमिषस्ते भवेद्रात्रेर्मुन्मेषस्ते भवेदिह संस्कारास्ते भवन्वेद न तदस्ति त्वया विना जगत्सर्वं शरीरं ते स्थैर्यं ते वसुधातनम् अग्निः कोपः प्रसादस्ते सोमश्रीवत्सलक्षणः त्वया लोकाश्रयः क्रान्ताः पुराणे विक्रमैस्त्रिभिः महेन्द्रश्च कृतो राजा बलिं बद्ध्वा महासुरं सीतालक्ष्मीर्भवान् विष्णुः देवः कृष्णः प्रजापतिः पदार्थं रावणस्येह प्रविष्टो मानुषीं तनुं तदिदं नः कृतं कार्यं त्वया धर्मभृतां वरा निहतो रावणो रामा प्रहृष्टो दिवामाक्रम अमोघं बलवीर्यं ते अमोघस्ते पराक्रमः अमोघं दर्शनं रामा न च मोघस्तवस्तव अमोघास्ते भविष्यन्ति भक्तिमन्तश्च ये नराः ये त्वां देवं ध्रुवं भक्ताः पुराणं पुरुषोत्तमं प्राप्नुवन्ति सदा कामान् इह लोके परत्र च इममार्षं स्तवं नित्यम् इतिहासं पुरातनं ये नराः कीर्तयिष्यन्ति नास्ति तेषां पराभवः प्राप्नुवन्ति सदा कामान् इह लोके परत्र च इममार्षं स्तवं नित्यम् इतिहासं पुरातनं ये नराः कीर्तयिष्यन्ति नास्ति तेषां पराभवः इत्यार्थे श्रीमद् रामायणे वाल्मीकीये युद्धकाण्डे श्रीरामस्तुतिर्नाम 50-तमः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् श्रीरामपट्टाभिषेकघट्टः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् शिरस्कञ्जलिमाधाय कैकेय्यानन्दवर्धनः बभाषे भरतो ज्येष्ठं रामं सत्यपराक्रमं शिरस्कञ्जलिमाधाय कैकेय्यानन्दवर्धनः बभाषे भरतो ज्येष्ठं रामं सत्यपराक्रमं पूजिता मामिका माता दत्तं राज्यमिदं मम तद्ददामि पुनस्तुभ्यं यथा त्वम् अददाम वा धुरमेकाकिनान्यस्तां वृषभेन बलीयसा किशोरीव गुरुं भारं नवोढुमहमुत्सहे वारिवेगेन महता भिन्नस्ये तुरिवक्षरन् दुर्बन्धनमिदं मन्ये राज्यच्छिद्रमासंवृतं गतिं खर इवाश्वस्य हंसस्येव च वायसः नान्वेन तु मत्स्यहे रामा तव मार्गमरिन्दमा यथा चारोपितो वृक्षो जातश्चान्तर्निवेशने महांश्च सुदुरारोहा
महास्कन्धः प्रशाखवान् शीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन् तस्य नानुभवेदर्थं यस्य हेतोः सरोप्यते एषोपमा महाबाहो त्वमर्थं वेत्तुमर्हसि यद्यस्मान् मनुजेन्द्रत्वं भक्तान् भृत्यान् न शाधिपिः जगदद्याभिषिक्तं त्वाम् अनुपश्यति सर्वतः प्रतपन्तमिवादित्यं मध्याह्ने दीप्ततेजसं तूर्यसङ्घातनिर्घोषैः काञ्चीनूप्रणिस्वनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघव यावदा वर्तते चक्रं यावती च वसुन्धरा तावत्त्वमिह सर्वस्य स्वामित्वमनुवर्तय भरतस्य वचश्रुत्वा रामः परपुरञ्जयः तथेति प्रतिजग्राह निशसा दासने शुभे ततः शत्रुघ्नवचनान् निपुन्नाश्मश्रुवर्धकाः सुखाहस्ताः सुशीघ्राश्च राघवं पर्युपासत पूर्वं तु भरते स्नाते लक्ष्मणेन च महाबले सुग्रीवे वानरेन्द्रे च राक्षसेन्द्रे विभीषणे विशोधितजटः स्नातः चित्रमाल्यानुलेपनः महार्हवसनो तस्थौ तत्र श्रियाज्वलन् प्रतिकर्म च रामस्य कारयामास वीर्यवान् लक्ष्मणस्य च लक्ष्मीवान् इक्ष्वाकुकुलवर्धनः प्रतिकर्म च सीतायाः सर्वा दशरथस्त्रियः आत्मनैव तदा चक्रुर्मनस्विन्यो मनोहरं ततो वानरपत्नीनां सर्वासामेव शोभनं चकार यत्नात् कौसल्या प्रहृष्टा पुत्रलालसा ततः शत्रुघ्नवचनात् सुमन्त्रो नामावसारथिः योजयित्वाभिचक्रामार्थं सर्वाङ्गशोभनम् अर्कमण्डलसङ्काशं दिव्यं दृष्ट्वा रथोत्तमम् आरुरोह महाबाहु रामः सत्यपराक्रमः सुग्रीवो हनुमांश्चैव महेन्द्रसदृशद्युति स्नातो दिव्यनिभैर्वस्त्रैर्जग्मुतुः शुभकुण्डलौ वराभरणसम्पन्नायुस्ताः शुभकुण्डलाः सुग्रीवपत्न्यः सीता च द्रष्टुं नगरमुत्सुकाः अयोध्यायां तु सचिवा राज्ञो दशरथस्य दिये पुरोहितं पुरस्कृत्य मन्त्रयामासुरर्थवत् अशोको विजयश्चैव सुमन्त्रश्चैव सङ्गताः मन्त्रयन् रामवृद्ध्यर्थं नगरस्य च सर्वमेवाभिषेकार्थं जना जयार्हस्य महात्मनः कर्तुमर्हथ रामस्य यज्ञन्मङ्गलपूर्वकम् इति ते मन्त्रिणः सर्वे सन्दिश्यतु पुरोहितं नगरानिर्ययुस्तूर्णं रामदर्शनबद्धबुद्धयः हरियुक्तं सहस्राक्षो रथमिन्द्र इवानघः प्रियजौ रथमास्थाय रामो नगरमुत्तमम् जग्राह भरतो रश्मीन् शत्रुघ्नश्छत्रमादधे लक्ष्मणो व्यजनं तस्य मूर्ध्नि सम्पर्यवीजयत् श्वेतं च बालव्यजनं जग्राह पुरतस्थितः अपरं चन्द्रसङ्काशं राक्षसेन्द्रो विभीषणः ऋषिसङ्घैस्तदाकाचे देवैश्च समरुद्गणैः स्तूयमानस्य रामस्य शुश्रुवे मधुरध्वनिः ततः शत्रुञ्जयं नाम कुञ्जरं पर्वतोपमम् आरुरोह महातेजा सुग्रीवः प्लवकर्षभः नवनागसहस्राणि ययुरास्थाय वानराः मानुषं विग्रहं कृत्वा सर्वाभरणभूषिताः शङ्खशब्दप्रणादैश्च दुन्दुभीनां च निस्वनैः प्रजयौ पुरुषव्याघ्रस्तां पुरीं हर्म्यमालिनीं ददृशुस्ते समायान्तं राघवं सपुरःसरं विराजमानं वपुचारथे नातिरथं तदा ते वर्धयित्वा काकुत्स्थं रामेण प्रतिनन्दिताः अनुजग्मुर्महात्मानं भ्रातृभिः परिवारितम् अमात्यैर्ब्राह्मणैश्चैव तथा प्रकृतिर्वृतः श्रिया विरुरुचे रामो नक्षत्रैरिव चन्द्रमाः सपुरोगामिभिस्तूर्गैः तालस्वस्तिकपानिभिः प्रव्याहरद्भिर्मुदितैः मङ्गलानि ययो वृतः अक्षतं जातरूपं च गावः कन्यास्तथा द्विजाः नरामोदकहस्ताश्च रामस्य पुरतो ययुः सख्यं च रामः सुग्रीवे प्रभावं चानिलात्मजे वानराणां च तत्कर्म राक्षसानां च तद्बलं विभीषणस्य संयोगमाचचक्षे च मन्त्रिणां श्रुत्वा तु विस्मयं जग्मुरयोध्यापुरवासिनः द्युतिमाने तदाख्याय रामो वानरसंवृतः हृष्टपुष्टजनाकीर्णामयोध्यां प्रविवेशः ततो ह्यभ्युत्थयन् पौराः
पताकास्ते गृहे गृहे ऐक्ष्वाकाध्युषितं रम्यमाससाद पितुर्गृहम् अथाब्रवीद्राजसुतो भरतं धर्मिणां वरम् अर्थोपहितया वाचा मधुरं रघुनन्दनः पितुर्भवनमासाद्या प्रविश्य च महात्मनः कौसल्यां च सुमित्रां च कैकेयीमभिवाद्य च यच्च मद्भवनं श्रेष्ठं सा शोकवनिकं महत् मुक्ता वैडूर्यसङ्कीर्णं सुग्रीवाय निवेदया तस्य तद्वचनं श्रुत्वा भरतः सत्यविक्रमः पानौ गृहीत्वा सुग्रीवं प्रविवेशतमालयं ततस्तैलप्रदीपांश्च पर्यङ्कास्तरणानि च गृहीत्वा विवशुः क्षिप्रं शत्रुघ्नेन प्रचोदिताः उवाच च महातेजा सुग्रीवं राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो सौवर्णान् वानरेन्द्राणां चतुर्णां चतुरो घटान् ददौ क्षिप्रं स सुग्रीवः सर्वरत्नविभूषितान् यथा प्रत्यूषसमये चतुर्णां सागराम्भसां पूर्णैर्घटैः प्रतीक्षध्वं तथा कुरुत वानराः एवमुक्ता महात्मानो वानरोपमाः उत्पेतुर्गगनं शीघ्रं गरुडा इव शीघ्रगाः जाम्बवांश्च हनूमांश्च वेगदर्शी चरवानरः ऋषभश्चैव कलशान् जलपूर्णानथानयन् नदीशतानां पञ्चानां जलं कुम्भेषु चाहरन् पूर्वात् समुद्रात् कलशं जलपूर्णमथानयत् सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितं ऋषभो दक्षिणात् तूर्णं समुद्रात् जलमाहरत् रक्तचंदन शाखाभिः संवृतं काञ्चनं घटं गवयः पश्चिमात्तोऽयम् आजहार महार्णवात् रत्नकुम्भेन महता शीतं मारुतविक्रमः उत्तराच्च जलं शीघ्रं गरुडानिलविक्रमः आजहार स धर्मात्मा नलः सर्वगुणान्वितः ततस्तैर्वानरश्रेष्ठैरानीतं प्रेक्ष्य तज्जलम् अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्चन्यवेदयत् ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सह सीतन्यवेशयत् ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सह सीतन्यवेशयत् वसिष्ठो वामदेवश्च जापालिरथकाश्यपः कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा अभ्यसिञ्चन्न रव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा अभ्यसिञ्चन्न रव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा ऋत्विग्भिर्ब्राह्मणैः पूर्वं कन्याभिर्मन्त्रिभिस्तदा योधैश्च वाभ्यसिञ्चंस्ते सम्प्रहृष्टाः सनैगमैः सर्वौषधिरसैर्दिव्यैर्देवतैर्नभसि स्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः ब्रह्मणा निर्मितं पूर्वं किरीटं रत्नशोभितम् अभिषिक्तः पुरायेन मनुस्तं दीप्ततेजसं तस्यान्ववाये राजानः क्रमाद्येनाभिषेचिताः सभायां हेमक्लुप्तायां शोभितायां महाजनैः रत्नैर्नानाविधिश्चैव चित्रितायां सुशोभनैः नानारत्नमये पीठे कल्पयित्वा यथाविधि किरीटेनैव ततः पश्चात् वसिष्ठेन महात्मना ऋत्विग्भिर्ब्राह्मभूषणैश्चैव समयोक्षत राघवः छत्रं तु तस्य जग्राह शत्रुघ्नः पाण्डुरं शुभं श्वेतं च वालव्यजनं सुग्रीवो वानरेश्वरः अपरं चन्द्रसङ्काशं राक्षसेन्द्रो विभीषणः मालाञ्ज्वलन्तीं वपुषा काञ्चनीं शतपुष्करां राघवाय ददौ वायुर्वासवेन प्रचोदितः सर्वरत्न समायुक्तं मणिरत्न विभूषितं मुक्ताहारं नरेन्द्राय ददौ शक्रप्रचोदितः प्रजगुर्देवगन्धर्वा ननृतश्चाप्सरोगणाः अभिषेके तदर्हस्य तदा रामस्य धीमतः भूमिः सस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ति च पुष्पाणि बभूवु राघवोत्सवे सहस्रशतमश्वानां धेनूनां च गवान् तथा ददौ शतं पुरुषान् पूर्वन् विजयेभ्यो मनुजर्षभः 30 कोटिर्हिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महार्हाणि च राघवः अर्करश्मि प्रतीकाशां काञ्चनीं मणिविग्रहां सुग्रीवाय सृजं दिव्यां प्रायच्छन्मनुजर्षभः वैडूर्यमणिचित्रे च वज्ररत्नविभूषिते वालिपुत्राय धृतिमानङ्गदायाङ्गदे ददौ
मणिप्रवरजुष्टं च मुक्ताहारम् अनुत्तमं सीतायै प्रददौ रामश्चन्द्ररश्मि समप्रभम् अरजे वाससि दिव्येषु शुभान्याभरणानि च अवेक्षमाना वैदेही प्रददौ वायुसूनवे अवमुच्यात्मनः कण्ठं धारं जनकनन्दनी अवैक्षत हरीन् सर्वान् भर्तारं च मुहुर्मुहुः तामिङ्गितज्ञः सम्प्रेक्ष्य बभाषे जनकात्मजां प्रदेहि सुभगे हारं यस्य तुष्टासि भामिनी पौरुषं विक्रमो बुद्धिर्यस्मिन्नेतानि सर्वतः ददौ सा वायुपुत्राय तं हारं सिदेक्षणा हनूमांस्तेन हारेण शुशुभे वानरऋषभः चन्द्रां शुचय गौरेण श्वेताभ्रेण यथाचलः ततो द्विविधमैन्दाभ्यां नीलाय च परं तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः सर्ववानरवृद्धाश्च ये चान्ये वानरेश्वराः वासोभिर्भूषणैश्चैव यथार्हं प्रतिपूजिताः विभीषणोऽथ सुग्रीवो हनुमान् जाम्बवांस्थिता सर्ववानरमुख्याश्च रामेण क्लिष्टकर्मणा यथार्हं पूजिताः सर्वैः रामैरत्नैश्च पुष्कलैः कामैरत्नैश्च पुष्कलैः प्रहृष्टमनसः सर्वे जग्मुरेव यथागतम् नत्वा सर्वे महात्मानं ततस्ते प्लवकर्षभाः विसृष्टाः पार्थिवेन्द्रेण किष्किन्धामभ्युपागमन् सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनं पूजितश्चैव रामेण किष्किन्धां प्राविशत्पुरीं रामेण सर्वकामैश्च यथार्हं प्रतिपूजिताः लब्ध्वा कुलधनं राजा लङ्कां प्रायाद्विभीषणः न सराज्यमखिलं शासतो निहतारिर्महायशाः राघवः परमोदारश्शास परया मुदा उवाच लक्ष्मणं रामो धर्मज्ञं धर्मवत्सलः आतिष्ठ धर्मज्ञमः सहेमां मया सहेमाङ्गां पूर्वराजाध्युषितां बलेन तुल्यं मया त्वं पितृभिर्धृता जातां यौवराज्यधुरमुद्वहस्व सर्वात्मना पर्यनुनीयमानो यदा न सौमित्रिरूपैति योगम् नियुज्यमानो विजयौवराज्ये ततोऽभ्यषिञ्चत् भरतं महात्मा पौण्डरीकाश्वमेधाभ्यां वाजपेयेन चासकृते अन्यैश्च विधैर्यज्ञैः अयजत् पार्थिवर्षभः राज्यं दशसहस्राणि प्राप्य वर्षाणि राघवः शताश्वमेधानाजक्रे सदश्वान् भूरिदक्षितान् आजानुलम्ब बाहुः समः स्कन्धः प्रतापवान् लक्ष्मणानुचरो रामः पृथिवीमन्वपालयत् राघवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम् ईजे बहुविधैर्यज्ञैः ससुहृज्ञातिबान्धवः न पर्यदेवन् विधवान् च व्यालकृतं भयं न व्याधितं भयं वापि रामे राज्यं प्रशासति निर्दस्युरभवल्लोको नानर्थः कञ्चिदस्पृशतु निचस्तवृद्धबालानां प्रेतकार्याणि कुर्वते सर्वं मुदितवेनासीत् सर्वो धर्मपरो भवतु राममेवानुपश्यन्तो नाभ्यहिंसन् परस्परम् आसन् वर्षसहस्राणि तथा पुत्रसहस्रिणः निरामया विशोकाश्च रामे राज्यं प्रशासति रामो राम इति प्रजानामभवन् कथाः रामभूतं जगदभूत् रामे राज्यं प्रशासति रामो राम इति प्रजानामभवन् कथाः रामभूतं जगदभूत् रामे राज्यं प्रशासति नित्यपुष्पा नित्यफलास्तरवस्कन्धविस्तृताः काले वर्षे च पर्जन्यः सुखस्पर्शश्च मारुतः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रा लोभविवर्जिताः सकर्मसु प्रवर्तन्ते तुष्टास्त्वैरेव कर्मभिः आसन् प्रजा धर्मरता रामे शासति नानृताः सर्वे लक्ष्मणसम्पन्नाः सर्वे धर्मपरायणाः दशवर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत् धन्यं यशस्यम् आयुष्यं राज्ञां च विजयावहम् आदिकव्यमिति त्वार्षं पुरा वाल्मीकिना कृतं धन्यम् अयशस्यम् आयुष्यं राज्ञां च विजयावहम् आदिकव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतं यः पठेत् शृणुयाल्लोके नरः पापाद्विमुच्यते पुत्रकामास्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनं महीं विजयते राजा रिपुंश्चाप्यध्यतिष्ठति राघवेन यथा माता सुमित्रा लक्ष्मणेन च भरतेनैव कैकेयी जीवपुत्रास्तथा स्त्रियः श्रुत्वा रामायणमिदं दीर्घमायुश्च विन्दति रामस्य विजयं चैव सर्वमक्लिष्टकर्मणः शृणोति य इदं काव्यम् आर्षं वाल्मीकिना कृतं श्रद्धध्यानोजितक्रोधो दुर्गान्यतितरत्यसौ समागमं प्रवासां ते लभते चापि बान्धवैः
प्रार्थितांश्च वरान् सर्वान् प्राप्नुयादिह राघवात् श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रशृण्वताम् विनायकाश्च साम्यन्ते गृहे तिष्ठन्ति यस्य वै विजयेतमहीं राजा प्रवासीत् स्वस्तिमान् व्रजेत् श्रियो रजस्वला श्रुत्वा पुत्रान् सूर्यनुत्तमान् पूजयंश्च पठंश्चैवमितिहासं पुरातनं सर्वपापात्रमुच्येत दीर्घमायुरवाप्नुयात् प्रणम्य शिरसा नित्यं प्रवर्तव्यं क्षत्रियैर्द्विजात् ऐश्वर्यं पुत्रलाभश्च भविष्यति न संशयः रामायणमिदं कृत्स्नं शृण्वतः पठतः सदा प्रीयते सततं रामस्य हि विष्णुः सनातनः आदिदेवो महाबाहुर्हरिनारायणः प्रभुः कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियश्च मुख्याः सुखमुत्तमं च श्रुत्वाशुभं कार्यमिदं महार्थं प्राप्नोति सर्वां भविचार्थसिद्धिं कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियश्च मुख्याः सुखमुत्तमं च श्रुत्वाशुभं कार्यमिदं महार्थं प्राप्नोति सर्वां भविचार्थसिद्धिं आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं सुखं च श्रोतव्यमेतन्नियनेन सद्भिः आख्यानो मोजस्करप्रवृद्धिकामैः एवमेतत्प्रावृत्तमाख्यानं भद्रमस्तु वः प्रव्याहृतविस्रब्धं बलं विष्णोः प्रवर्धताम् बलं विष्णोः प्रवर्धताम् बलं विष्णोः प्रवर्धताम् देवाश्च सर्वे तुष्यन्ति ग्रहणात् श्रवणात् तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा भक्त्या रामस्य ये चेमां संहितामृषणा कृतां लेखयन्ति ह च नरास्तेषां वासस्त्रिविष्टिपे भक्त्या रामस्य ये चेमां संहितामृषणा कृतां लेखयन्ति ह च नरास्तेषां वासस्त्रिविष्टिपे इत्यार्षे श्रीमद् रामायणे वाल्मीकिये युद्धकाण्डे रामपट्टाभिषेको नाम 31-उत्तरशततमः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीरामचन्द्रश्रितपारिजातः समस्तकल्याणगुणाभिरामः सीतामुखाम्बोर्हचञ्चरीको निरन्तरं मङ्गलमातनोतु। अथ सुन्दरकाण्डे प्रथमः सर्गः। ततो रावणनीतायाः सीतायाः शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पथि। ततो रावणनीतायाः सीतायाः शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पथि। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। एवमेतत्पुरावृत्तमाख्यानं भद्रमस्तु वः प्रव्याहृतविस्रब्धं बलं विष्णोः प्रवर्धताम् बलं विष्णोः प्रवर्धताम् बलं विष्णोः प्रवर्धताम्। लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषां देवरस्यामो हृदये च प्रतिष्ठितः। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः। कावेरी वर्धतां काले काले वर्षतु वासवः श्रीरङ्गनाथो जयतु श्रीरङ्गश्रीश्च वर्धताम्। स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः। गो ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। मङ्गलं कौसलेन्द्राय महनीय गुणाध्वजे चक्रवर्ति तनूजाय सार्वभौमाय मङ्गलं। वेद वेदान्त वेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं। विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलं। पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलं। त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयम्नां धीरोदाराय मङ्गलं। सौमित्रिणा च जानक्या चापबाणासिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलं। दण्डकारण्यवासाय खण्डितामरशत्रवे गृध्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलं। सागरं सवरीदत्तफलमूलाभिलाषिने सौलभ्य परिपूर्णाय सत्त्वोद्रिक्ताय मङ्गलं। हनुमत्समवेताय हरीशाभीष्टदायिने बालिप्रवथनायास्तु महाधीराय मङ्गलं। श्रीमते रघुवीराय सेतोल्लङ्घितसिन्धवे जितराक्षसराजाय रणधीराय मङ्गलम्। आसाद्य नगरीं दिव्यामभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम्। मङ्गलाशास्त्रपरैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। यदक्षरपदभ्रष्टं मात्राहीनन्ति यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते।
कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते भावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि सर्वं श्रीकृष्णार्पणमस्तु। श्री सुंदरकांड गोचाय नमः। श्री सीता रघुनंदन परब्रह्मणे नमः। हनुमते नमः। एते गन्धाग्धपुष्पधूपदीपोत्तरीयाभरणाद्यलङ्काराः సర్వోపచారాః। ఇప్పుడు మీ అందరికీ కూడా వేద ఆశీర్వచనం, దాంతో మన ఈ 9 రోజుల సుందరకాండ పారాయణని మనం పూర్తి చేసుకొని రేపటి రోజున స్వామిని అమ్మతో కలిపి కళ్యాణాన్ని అంతటా చేసుకుంటున్నాం. అందరూ ఆ కళ్యాణాన్ని కూడా మీకు వీలైనటువంటి స్థానంలో సేవించుకోవచ్చు. ఓం నమోగ్నయేగ్నయే నమోగ్నయేగ్నయే నమో నమోగ్నయే పృథివీక్షితే పృథివీక్షితేగ్నయే నమో నమోగ్నయే పృథివీక్షితే అగ్నయే పృథివీక్షితే పృథివీక్షితేగ్నయేగ్నయే పృథివీక్షితే లోకస్పృతే లోకస్పృతే పృథివీక్షితేగ్నయేగ్నయే పృథివీక్షితే లోకస్పృతే పృథివీక్షితే లోకస్పృతే లోకస్పృతే పృథివీక్షితే పృథివీక్షితే లోకస్పృతే లోకం లోకం లోకస్పృతే పృథివీక్షితే పృథివీక్షితే లోకస్పృతే లోకం పృథివీక్షిత ఇది పృథివీక్షితే లోకస్పృతే లోకం లోకం లోకస్పృతే లోకస్పృతే లోకమస్మా అస్మై లోకం లోకస్పృతే లోకస్పృతే లోకమస్మై లోకస్పృత ఇది లోకస్పృతే లోకమస్మా అస్మై లోకం లోకమస్మై యజమానాయ యజమానాయ అస్మై లోకం లోకమస్మై యజమానాయ అస్మై యజమానాయ యజమానాయ అస్మా అస్మై యజమానాయ దేహి దేహి యజమానాయ అస్మా అస్మై యజమానాయ దేహి యజమానాయ దేహి దేహి యజమానాయ యజమానాయ దేహి నమో నమో దేహి యజమానాయ యజమానాయ దేహి నమః దేహి నమో నమో దేహి దేహి నమో వాయవే వాయవే నమో దేహి దేహి నమో వాయవే నమో వాయవే వాయవే నమో నమో వాయవే అంతరిక్షక్షితే అంతరిక్షక్షితే వాయవే నమో నమో వాయవే అంతరిక్షక్షితే వాయవే అంతరిక్షక్షితే అంతరిక్షక్షితే వాయవే వాయవే అంతరిక్షక్షితే లోకస్పృతే లోకస్పృతే అంతరిక్షక్షితే వాయవే వాయవే అంతరిక్షక్షితే లోకస్పృతే అంతరిక్షక్షితే లోకస్పృతే లోకస్పృతే అంతరిక్షక్షితే అంతరిక్షక్షితే లోకస్పృతే లోకం లోకం లోకస్పృతే అంతరిక్షక్షితే అంతరిక్షక్షితే లోకస్పృతే లోకం అంతరిక్షక్షిత ఇత్యంతరిక్షక్షితే లోకస్పృతే లోకం లోకం లోకస్పృతే లోకస్పృతే లోకమస్మా అస్మై లోకం లోకస్పృతే లోకస్పృతే లోకమస్మై లోకస్పృత ఇది లోకస్పృతే లోకమస్మా అస్మై లోకం లోకమస్మై యజమానాయ యజమానాయ అస్మై లోకం లోకమస్మై యజమానాయ अस्मै यजमानाय यजमानाय अस्मा अस्मै यजमानाय देहि देहि यजमानाय अस्मा अस्मै यजमानाय देहि यजमानाय देहि देहि यजमानाय यजमानाय देहि नमो नमो देहि यजमानाय यजमानाय देहि नमः देहि नमो नमो देहि देहि नमो नमो देहि यजमानाय यजमानाय देहि देहि नमः सूर्याय सूर्याय यजमानाय देहि देहि नमः सूर्याय नमः सूर्याय सूर्याय नमो नमः सूर्याय दिविस्पृते दिविस्पृते सूर्याय नमो नमः सूर्याय दिविस्पृते सूर्याय दिविस्पृते दिविस्पृते सूर्याय सूर्याय दिविस्पृते लोकस्पृते लोकस्पृते दिविस्पृते सूर्याय सूर्याय दिविस्पृते लोकस्पृते दिविस्पृते लोकस्पृते लोकस्पृते दिविस्पृते दिविस्पृते लोकस्पृते लोकं लोकं लोकस्पृते दिविस्पृते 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 लोकस्पृते लोकं दिविस्पृत इति दिविस्पृते लोकस्पृते लोकं लोकं लोकस्पृते लोकस्पृते लोकमस्मा अस्मै लोकं लोकस्पृते लोकस्पृते लोकमस्मै लोकस्पृत इति लोकस्पृते लोकमस्मा अस्मै लोकं लोकमस्मै यजमानाय यजमानाय अस्मै लोकं लोकमस्मै यजमानाय अस्मै यजमानाय यजमानाय अस्मा अस्मै यजमानाय देहि देहि यजमानाय अस्मा अस्मै यजमानाय देहि यजमानाय देहि देहि यजमानाय यजमानाय देहि देहीति देहि
नमोऽग्नये पृथिवीक्षिते लोकस्पृते लोकमस्मै यजमानाय देहि नमो वाजवेऽन्तरिक्षक्षिते लोकस्पृते लोकमस्मै यजमानाय देहि नमः सूर्याय दिवीक्षिते लोकस्पृते लोकमस्मै यजमानाय देहि शतमानं भवतु शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति सर्वेषां भक्तजनानाम् आयुरारोग्यैश्वर्याभिवृद्धिरस्तु धन कनक वस्तुवाहनाभिवृद्धिरस्तु श्री सीता लक्ष्मण भरत शत्रुघ्न मत्समेत रामचंद्र स्वामिनः परिपूर्ण कृपाकटाक्ष सिद्धिरस्तु श्री सुंदरकांड फल सिद्धिरस्तु अस्मदाचार्यवर्याणां श्री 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 त्रिदंड श्रीमन्नारायण रामानुज चिन्नजीयर स्वामिवर्याणां मंगलाशासनं नित्यास्तु सत्या एता आचरस्सन्तु सत्याः सन्तु यजमानस्य कामाः हरि ओम। ఈ 9 రోజులు పారాయణలో పాల్గొన్న మీ అందరికీ కూడా రాముడి యొక్క అనుగ్రహం సుందరకాండ పారాయణ ఫలితం మీకు అందాలని భావిస్తూ అందరికీ కూడా జై శ్రీమన్నారాయణ. రేపటి శ్రీరామనవమి శుభాకాంక్షలు అందరికీ. జై శ్రీమన్నారాయణ. మీ అందరు చాలా శ్రద్ధగా అన్వయించారు. మీ శ్రద్ధలు ఇలాగే శ్రద్ధాభక్తులు ఇలాగే కొనసాగాలి, రాముని అనుగ్రహం కలగాలని ఆశిస్తున్నాం. జై శ్రీమన్నారాయణ. జై శ్రీమన్నారాయణ అండి. దీని ద్వారా వీక్షిస్తున్నటువంటి భక్తులకి, పారాయణాన్ని కొనసాగిస్తున్నటువంటి వారందరికీ కూడా రాముడి అనుగ్రహం కలుగుతూ మీ బాధలన్నీ తీరి ఆయురారోగ్యాలు ప్రసాదించబడాలని ఆశిస్తూ రేపటి శ్రీరామనవమి శుభాకాంక్షలు తెలుపుతూ అందరికీ జై శ్రీమన్నారాయణ.